चन्दनाचर्चितोद्धारपीनांसकम् इन्दिरा चञ्चलापाङ्गनीराजितं मन्दरोद्धारिपृथुभुजा भोगिनं प्रीणयामो वासुदेवं देवतामण्डलाखण्डमण्डलम् प्रीणयामो वासुदेवम् सृष्टिसंहारलीलाविलासात्ततं पुष्टषाड्गुण्यसद्विग्रहोल्लासिनं दुष्टनिःशेषसंहारकर्मोद्यतं हृष्टपुष्टानुशिष्टप्रजासंश्रयं प्रीणयामो वासुदेवं देवता अनुष्टुप्छन्दः सीता शक्तिः श्रीमद्हनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः तदज्ञानं ध्यायेताजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदावन् नानालङ्कारदीप्तं ददतमुजटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पूसां महापातकनाशनं ध्यात्वा नीलोपलश्यामं रामं राजीवलोचनं
जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासीतूर्णधनुर्बाण पाणिन्नक्तं चरान्तम्। जय राम